इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी नीत्यायोग भवने प्रमुखैः अर्थशास्त्रिभिः सह उपवेशनम् अकरोत्। नवदिल्ल्यां बंगाल की खाड़ी इति द्वितीयं बहुक्षेत्रीय प्रौद्योगिक्यार्थिक सहयोगाय प्रतिबद्धानां विदेशमन्त्रिणाम् उपवेशनम् अद्य समारब्धम्। निर्वाचनायोगस्य 6 सदस्यैः झारखण्ड राज्ये विधानसभा निर्वाचनस्य सन्नद्धता परीक्षिता। सर्वोच्च न्यायालयेन नीट स्नातक परीक्षा प्रकरणे न्यायिक श्रवण प्रक्रिया अस्य मासस्य 18 दिनाङ्कं यावत् स्थगिता। अपि च भारतीय ऋतुविज्ञान विभागेन देशस्य विभिन्न भागेषु वृष्टेः संभावना अनुमानिता। उत्तरप्रदेशे च जलाप्लावन प्रभावितानां क्षेत्राणाम् उद्धारणाय सेना समाहूता। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी केन्द्रीय आय व्यय संकल्पपत्रस्य प्रस्तुतेः प्राक् नीत्यायोग भवने प्रमुखैः अर्थशास्त्रिभिः सह उपवेशनम् अकरोत्। उपवेशनेऽस्मिन् वित्तमन्त्री निर्मला सीतारामनः, नीत्यायोगस्य उपाध्यक्षा सुमन बेरी, प्रधानमन्त्रिणः प्रमुख सचिवः पीके मिश्रः, शीर्षाः अर्थशास्त्रिणः, अर्थशास्त्र विशेषज्ञाश्च समुपविष्टाः आसन्। संसदः आय व्यय प्रतिवेदनात्मकं सत्रं जुलाई मासस्य 22 दिनाङ्कतः समारभते। अग्रिमे च दिवसे वित्तमन्त्री निर्मला सीतारामनः लोकसभायां सत्रस्यास्य केन्द्रीय बजटाख्यम् आय व्यय संकल्पपत्रं प्रस्तोष्यति। ध्यातव्यम् अस्ति यत् नरेन्द्र मोदिनः तृतीय कार्यकालस्य इदं प्रथमं संकल्पपत्रं प्रस्तोष्यते। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रोक्तवान् यत् भारताय बिम्स्टेक तस्य प्रतिवेशि प्रथमः एक्ट ईस्ट सागर दृष्टिकोणः इत्येतेषां प्रतिनिधित्वं करोति। डॉक्टर जयशंकरः नवदिल्ल्यां बंगाल की खाड़ी इति विषये आयोजिते द्वितीये सम्मेलने बहुक्षेत्रीय प्रौद्योगिक्यार्थिक सहयोगाय प्रतिबद्धानां विदेशमन्त्रिणाम् उपवेशने सम्बोधयन् आसीत्। सः प्रोक्तवान् यत् प्रत्येकं प्रयासः बंगालखाड़ी इत्यस्मिन् विषये विशिष्टध्यानं प्रदातुं क्रियते, यत्र सहयोगात्मक क्षमता चिरकालादप्राप्या वर्तते। डॉक्टर जयशंकरः पुनः अकथयत् यत् विदेशमन्त्रिणां सन्देशः स्पष्टः भवितव्यः यत् ते सर्वे बंगालखाड़ी क्षेत्रस्य देशानां मध्ये नवोर्जायै, नवसंसाधनाय, सहयोगाय च प्रतिबद्धताम् आनेतुं प्रतिबद्धाः सन्ति। सः प्रोक्तवान् यत् क्षमता निर्माणार्थिक सहयोग सदृशानि दीर्घकालिक लक्ष्याणि सन्ति। यैः सबलं प्रतिपादितं यत् बिम्स्टेक सदृशेन पूरकानुकूल समूहेन निश्चितरूपेण उच्चाकांक्षाः स्वीकरणीयाः। डॉक्टर जयशंकरः इदमपि अकथयत् यत् रिट्रीट इत्यस्य प्रथमे भागे संपर्क संस्था निर्माण, व्यापार, व्यावसायान्तरिक्ष सहयोग, स्वास्थ्याधारभूत संरचना, क्षमता निर्माण चेत्यादिषु विषयेषु चर्चा करिष्यते। वरिष्ठयोः उपनिर्वाचनायुक्तयोः नितेश व्यासस्य, धर्मेन्द्र शर्मणश्च अध्यक्षतायां निर्वाचनायोगस्य 6 सदस्यैः झारखण्ड राज्ये विधानसभा निर्वाचनस्य सन्नद्धता परीक्षिता। 6 सदस्यानां दलेन झारखण्डस्य सर्वैः जनपद निर्वाचनाधिकारिभिः सह उपवेशनम् आचरितम्। इतः प्राक् निर्वाचनायोगेन झारखण्डस्य मुख्य निर्वाचनाधिकारिणा सह अन्यैः निर्वाचनाधिकारिभिः समम् अपि उपवेशनं समाचरितम् आसीत्। सर्वोच्च न्यायालयेन नीट स्नातक परीक्षा प्रकरणे न्यायिक श्रवण प्रक्रिया अस्य मासस्य 18 दिनाङ्कं यावत् स्थगिता। भारतस्य मुख्य न्यायाधीशस्य DY चन्द्रचूडस्य अध्यक्षतायां पीठेन केन्द्र सर्वकारेण NTA इत्यभिकरणेन च न्यायालये प्रख्यापिते प्रत्युत्तरे विपक्षी दलानां प्रतिक्रियायै एतत् स्थगनं कृतमस्ति।
अवधेयं यत् शीर्षन्यायालये अद्य विवादास्पदं नीट स्नातक प्रवेश परीक्षया सम्पृक्तासु याचिकासु श्रवणप्रक्रिया सुनिश्चितम् आसीत्। एतासु मई मासस्य 5 दिनाङ्के जातायां परीक्षायाम् अनियमितता कदाचारयोः आरोपं प्रतिपादयन्त्यः पुनः परीक्षायाः च याचिकाः सम्मिलिताः सन्ति। बुधवासरे प्रस्तुते एकस्मिन् प्रतिवेदने केन्द्रेण प्रोक्तं यत् सर्वोच्च न्यायालयस्य निर्देशानुसारं शिक्षा मन्त्रालयेन नीट स्नातक परीक्षायाः परिणामस्य व्यापक विश्लेषणाय आईआईटी मद्रासः सम्प्रार्थितः वर्तते। संस्कृत वार्तायाः संस्करणम् इदम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय जीवाश्म तैल प्राकृतिक वात्येधन मन्त्री हरदीप सिंह पुरी अकथयत् यत् सर्वकारस्य उद्देश्यम् अन्वेषणोत्पादन गतिविधीनाम् अन्तर्गतं 30-उत्तर-2000 यावत् देशस्य अन्वेषणक्षेत्रं संवर्ध्य 10 लाख वर्ग किलोमीटर मितं कर्तुम् अस्ति। श्रीपुरी अद्य नवदिल्ल्याः भारतमण्डपम् इत्यस्मिन् स्थले हाइड्रोकार्बन महानिदेशालयेन आयोजितम् ऊर्जा वार्ता इति कार्यक्रमं सम्बोधयन् आसीत्। सः प्रोक्तवान् यत् सर्वकारेण सूचनाधारितस्य अन्वेषणस्य संवर्धने बृहन्निवेशः कृतः अस्ति। श्रीपुरी पुनः अकथयत् यत् हाइड्रोकार्बन अन्वेषणस्य विकासस्य विशिष्टार्थिकक्षेत्रस्य नवीन भूकम्प सम्बद्ध सूचनायाः च अधिग्रहणे 500 कोट्यधिक 700 रूप्यकाणां निवेशः क्रियते। केन्द्रीय स्वास्थ्य मन्त्री जगत् प्रकाश नड्डा इत्यनेन विश्व जनसंख्या दिवसावसरे अद्य नवदिल्ल्यां परिवार नियोजनाय सुगम प्रतिदर्शस्य अनावरणं विहितम् अस्ति। विभिन्न राज्याणां स्वास्थ्य परिवार कल्याण विभागैः सह जाते एकस्मिन् आभासीयोपवेशने श्री नड्डा प्रोक्तवान् यत् अद्य भारते परिवार नियोजनस्य अतीत वर्तमान भविष्याणाम् आत्मनिरीक्षणावसरः अस्ति। सः प्रोक्तवान् यत् आगामी रणनीतयः राष्ट्रिय परिवार स्वास्थ्यस्य सर्वेक्षणस्य सूचकाङ्कैः सह प्रतिस्थापनीयाः। सहैव उच्च जनसंख्या समन्वितेषु राज्येषु विशिष्ट ध्यानं प्रदातव्यम्। भारतीय ऋतुविज्ञान विभागेन सूचितं यत् सोमवासरं यावत् कोङ्कण गोवाभ्यां सह मध्य महाराष्ट्रस्य केषुचित् भूभागेषु तटीय कर्णाटके च सघनवर्षायाः सम्भावना अस्ति। गुजरात प्रदेशे अपि अग्रिमदिनत्रयं यावत् वर्षाधिक्यस्य सम्भावना प्रबला सञ्जाता अस्ति। विभागेन एतदपि प्रोक्तं यत् पश्चिम बंगालः सिक्किम मेघालय बिहार प्रदेशेषु अद्य वर्षा भवितुं शक्नोति। तथैव उत्तरप्रदेश मध्यप्रदेशयोः केषुचित् भागेषु अपि वर्षायाः सम्भावना अस्ति। भूरिशः वर्षात्वेन उत्तरप्रदेशस्य कतिपयभागाः जलमग्नाः सञ्जाताः। जलाप्लावनात् रक्षणाय आपदुद्धारभियाने सेना समाकलितास्ति। केन्द्रीय मध्य सूर्या कमाण्ड इत्याख्येन सैन्यांशद्वयं शाहजहांपुर मण्डलं प्रति प्रेषितम् अस्ति। गर्रा खन्नौत नद्योः धारायां सम्प्रत्यपि 250 जनाः अवरुद्धाः सन्ति। एतन्मध्ये मुख्यमन्त्री योगी आदित्यनाथः अद्य श्रावस्ती बलरामपुर जनपदयोः जलाप्लावितक्षेत्रयोः परिभ्रमणे अस्ति। उत्तरप्रदेशस्य 12 जनपदानां 33,600 ग्रामाः सङ्कटापन्नाः सन्ति। जलाप्लावेन शतशः योजन परिमिता कृषियोग्या भूमिः जलमग्ना अस्ति। 8 लक्षाधिकाः जनाः प्रभाविताः सन्ति। ऋतुविज्ञान विभागेन गोवा प्रदेशाय अपि रक्तवार्णिकी सञ्चेतना प्रसारिता अस्ति। उत्तराखण्डे च बद्रीनाथ राष्ट्रिय राजमार्गः चमोली जनपदे अद्य तृतीये दिने अवरुद्धः अस्ति। इति वार्ताः।